निर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद स भूमिर्विश्वतो कृत्वा अत्यतिष्ठत्तशाङ्गुलम् पुरुष एवेदगं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा अभोज्यायादुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतद्दिवि त्रिपादोऽध्व उदैः पुरुषः पादोऽस्येहा भवात् पुनः ततो विश्वं व्यक्रामत् शासनाशने अभि तस्मात् विराट जायत विराजो अधिपुरुषः स जातो परिधयः त्रिसप्तसमिधः कृताः देवाय यज्ञं तद्गानाः अभद्रं पुरुषं पशुं तैयज्ञं बर्हिषे प्रोक्षन् पुरुषं जातमग्रतः शान्तिः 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 सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद स भूमिर्विश्वतो कृत्वा अत्यतिष्ठत्तशाङ्गुलम् पुरुष एवेदगं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा अभोज्यायादुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतद्दिवि त्रिपादोऽध्व उदैः पुरुषः पादोऽस्येहा भवात् पुनः ततो विश्वं व्यक्रामत् शासनाशने अभि तस्मात् विराट जायत विराजो अधिपुरुषः स जातो परिधयः त्रिसप्तसमिधः कृताः देवाय यज्ञं तद्गानाः अभद्रं पुरुषं पशुं तैयज्ञं बर्हिषे प्रोक्षन् पुरुष